जय श्रीकृष्ण ॐ परमात्मने नमः श्रीमद्भगवद्गीता अतद्वादशोऽध्यायः अर्जुन उवाच एवं सततयुक्ताय भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तन् के योगवित्तमाः श्रीभगवानुवाच मय्यावेश्यमनो ये मान् नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमामताः ये त्वाक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तयन् च सन्नियं येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता, अव्यक्ता हि गतिर्दुःखन् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्धा, मय्यावेशितचेतसां मय्येव मन आदत्स्व मयि बुद्धिन्निवेशय निवशिष्यसि मय्येव संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्दनञ्जय अभ्यासेऽप्यसमर्तोऽसि मत्कर्म परमो भव मधर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागन् ततः कुर्यतात्मवान् श्रेयो हि ज्ञानमभ्यासाच् ज्ञानाध्यानौ विशिष्यते ध्यानात् कर्मफलत्यागस् त्यागाच्छान्तिरनन्तरम् अद्वेष्ठा सर्वभूतानां मैत्रकरुण एव च निर्ममो निरहङ्कारस् समधुक्तः सुकक्षमी सन्तुष्टस् सततं सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर् यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षस् सुचिर्दक्षा उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षती शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समःौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समःसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिधै यथोक्तं पर्युपासते श्रद्दधाना मत्परमा भक्तास्तेतीव मे प्रियाः ॐ तस्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु